पुष्पमालाभिषेकं करिष्यामहे ओम भूर्भुवः स्वः भूर्भुवः स्वः नमः विसृज्य सत्यवदानं प्रपद्यामि आवाहयामि सत्यवदाताजवे नमो नमः आसनं समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि अति भवे भवसां हस्तयोः पाद्यं समर्पयामि भगवत्थराज नमः मुखे आजमनीयं समर्पयामि कामदेवाय नमः स्नानं नमस्ते रत्नमन्यमवदाय नमः नमस्ते अस्तधनमने बाभ्यामदने नमः जातैशस्यवदमाजमं बभूवदे नमः शुभादत्यायादवदनार्जमयायादे ऋतुजवादनारभवाभाप्रकाशने जगानस्तनवासन्दमजागिरजन्ताविदाकशी ज्ञानोपरिजन्तास्ते शवाङ्गिरत्वदाङ्गिरमानोसे पुरजन्जगदोषमेरवदात्तागिरिशाक्षावदामसे यथारसर्वमुद्रगलक्ष्मगोसमनासदो प्रथमो देव्याभिषको हेतुस्तुधर्वाय जन्मयं सर्वाश्रयन्तान्यः सौजस्ताम्रो अर्णवप्रस्य मङ्गलाय देवावरुद्राभिषोदस्यवासासदोमे रागे क्रमेण स्तमहस्ते भवभवेदनो यास्मान् दृष्टवदत्वयक्ष्मया परद्भजास्ते स्वादिधायानादोदायुधवे भाभ्यामद्रजनमोराभ्यां तपजन्मने परिजनमोहेतरस्मान् गृणक्तविस्मदः अस्मन्नजेहितं भगवन् विश्वे स्मराय महादेवाय त्र्यम्बकाय कृपाण्डकाय त्रिकाग्निकालाय कालाग्निरुद्राय देवकण्ठाय प्रभुदुर्जयाय दत्वे सदाशिवाय श्रीमन्महादेवाय नमः नमः शान्तपदये नमो नमः वृक्षेभ्यः पशूनां नमो नमः सस्मिञ्जराजदेवदेवतेनां नमो नमः मग्नभागव्याजनेन्दानां नमो नमो हरिकेकाजोपवीते पुष्पानां नमो नमो भवस्ये जगदां नमो नमो रुद्राजाय क्षेत्राणां नमो नमः सूतायाहत्याजवरानां नमो नमो रोहिराजस्तपदये वृक्षाणां नमो नमो मन्त्रणे बागराज वृक्षाणां नमो नमो भूमन्त्रे बालस्तदाजोत्रेणां नमो नमः देवतेनां नमो नमः